पालयाच्युत पालयार्जित पालय कमलालय लीलया धृतभूधराम्बुरुहोदर स्वजनोदर मध्वमानस पद्मभानुसमं स्मर प्रतिमं स्मर स्निग्धनिर्मलशीतकान्तिलसन्मुखं करुणोन्मुखम् हृद्यकम्बुसमानकन्धरमक्षयं दुरितक्षयम् स्निग्धसंस्तुतरूप्यपीठकृतालयं हरिमालयम् अङ्गदादिसुशोभिपाणियुगेन संक्षुभितैनसम् तुङ्गमाल्यमणीन्द्रहारसरोरसं खलनीरसम् मङ्गलप्रदमन्थदामविराजितं भजताजितम् तं गृणे वररूप्यपीठकृतालयं हरिमालयम् पीनरम्यतनोदरं भज हे मनः शुभ हे मनः स्वानुभावनिदर्शनाय दिशन्तमर्थिसुषन्तमम् आनतोऽस्मि निजार्जुन प्रियसाधकं खलबाधकम् हीनतोज्झितरूप्यपीठकृतालयं हरिमालयम् हैमकिङ्किणिमालिकारशनाञ्चितं तमवञ्चितम् कम्रकाञ्चनवस्त्रचित्रकटिं घनप्रभया घनम् नम्रनागकरोपमोरुमनामयं शुभधीमयम् नौम्यहं वररूप्यपीठकृतालयं हरिमालयम् वृत्तजानुमनोघ्नजङ्घममोहदं परमोहदम् रत्नकल्पनखद्विषाहृतहृत्तमस्ततिमुत्तमम् प्रत्यहं रचितार्चनं रमया स्वया गतया स्वयम् चित्तचिन्तय रूप्यपीठकृतालयं हरिमालयम्